व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि सहृदयाः सज्जनाः जिज्ञासवः छात्राः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्य महाभाष्यव्याख्याने। महाभाष्यस्य अनन्तरं सिद्धान्तकौमुदी व्याख्याकारेषु तावत् भट्टोजीदीक्षितः अथ च नागेशभट्टः एतौ उभौ अपि तत्र गभीरौ विचारौ कुर्वतः फलतः अत्र भट्टोजीदीक्षितस्य यः विचारः सः पूर्वम् अस्माभिः स्मृतः। नागेशभट्टस्यापि स्मरणं पूर्वदिनेऽपि सञ्जातम्। अवशिष्टः यः विचारः स अधुना उच्यते। भाष्यकारदृष्ट्या यः अन्योन्याश्रय दोषः उपस्थापितः तस्य समाधानं भगवता भाष्यकारिणापि एकशेष निर्देशाद्वा सिद्धम् एवं रूपेण तत्र प्रतिपादितम्। एकशेष इति शब्दस्य नागेशभट्टः तत्र तन्त्रं स्वीकृतवान् तस्य अर्थम्। अथ च भट्टोजीदीक्षितः हल च एवं रूपेण तत्र समाहारद्वन्द्वं तत्र एकशेषं मत्वा तस्मिन् विषये समाधानं भट्टोजी तत्र पैयटः विहितवान्। सोऽपि विचारः सञ्जातः। तस्मिन् विषये एव नागेशभट्टः तत्र व्याख्यातवान् यत् हलः अन्त्यं हलन्त्यम् इति प्रथमं हल पदम् आदाय अत्र षष्ठी समासः यद्यपि भवितुम् अर्हति हल च यतो हि हलो अन्त्यं हलन्त्यम् इति भवति तत्र, किन्तु द्वितीयः यः हल पदार्थः तेन सह अन्त्यपदार्थस्य तत्र सम्बन्धविवक्षा कथं भवितुम् अर्हति। यतो हलो अन्त्यं हलन्त्यं यदा उच्यते तदा द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकमेव सम्बध्यते इति रीत्या हल इति पदस्य हलनिष्ठा या षष्ठी तत्र अवयत्वेन अन्त्यपदार्थे अन्वयः भवति यदा हल इति पदेन हलिसूत्रं गृह्यते। किन्तु यदा हल इति हलवर्णः गृह्यते तर्हि तत्र कथं स्यात् इति हलरूपान्त्यमेव तत्र स्वरूपं विद्यते। तत्र षष्ठी समासः कथं भवितुमर्हति इति विषये नागेशभट्टः कथितवान् अन्ते राहोः शिरः इतिवत् षष्ठी उच्चारयितुः एकशेष निर्देशः बोधस्तु आवृत्त्या इति बोधः रूपेण समाधानं तत्र दत्तम्। अत्र नागेशभट्टः अपरम् अन्योन्याश्रयदोषम् अत्र उपस्थापितवान्। सः कथयति हलन्त्यम् इति सूत्रस्य निषेधसूत्रं वर्तते न विभक्तौ तस्मात् इति सूत्रम्। अत्र विभक्तिपदबोध्यं सुप्तिङ् इति शब्दौ भवतः बोध्यम्। तत्र सुप्तिङ् इत्युभयोः ज्ञानं तदैव स्यात् यदा हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधः स्यात्।
हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधः तदैव स्यात् यदा निषेधशास्त्रस्य वाक्यार्थबोधः स्यात्। निषेधशास्त्रस्थं पदद्वयं तिङ्पदं सुपदं विभक्तिबोध्यं बोध्ये वर्तेते तयोः यावत् ज्ञानं न भवति तावत् न विभक्तो तस्मात् सूत्रस्य वाक्यार्थबोधः न भवति। यावद् वाक्यार्थबोधः न भवति तावत् हलन्त्यमिति सूत्रस्य वाक्यार्थबोधोऽपि न भवितुमर्हति। यतो हि तत्र निषेधवाक्यबोधोत्तरमेव निषेध्यशास्त्रस्य वाक्यार्थबोधः इति तत्र नियमः भवति इति विषयम् अत्र उपस्थापयति नागेशभट्टः। नन्वेवापि न विभक्तो इति विभक्तिपदबोध्य सुक्तिं बोधो हलन्त्यमिति वाक्यार्थबोधोत्तरं तद्बोधश्च अपवादवाक्यार्थबोधोत्तरम् इति अन्योन्याश्रयः तदवस्थ एव। अत्र अपवादवाक्यस्य चर्चा कृता वर्तते। अपवादशब्दः अत्र निषेधपरः वर्तते। यतो अपवादवदेव भूमिका निषेधशास्त्रस्यापि भवति। तस्मिन् विषये अग्रेपि तत्र विचारः भविष्यति। साम्प्रतं तत्र इत्थमेव यतो हि अपवादशास्त्रमपि तत्र उत्सर्गशास्त्रं प्रबाध्य प्रवर्तते। अपवादशास्त्रवाक्यार्थबोधानन्तरमेव तत्र उत्सर्गशास्त्रस्य वाक्यार्थबोधः भवति। तथैव तद्धर्ममादाय एव अत्र एवं भूतः विचारः समागतः यत् निषेधशास्त्रवाक्यबोधोत्तरमेव निषेध्यशास्त्रस्य वाक्यार्थबोधः भवति। फलतः अत्र अन्योन्याश्रयदोषः पुनरपि आपतति इति अयं प्रश्नः समागतः। यद्यपि अयं विचारः तत्र हलन्त्यमिति सूत्रस्य भाष्ये नास्ति, किन्तु अत्र इयम् उक्तिः नागेशभट्टस्य नूतना प्रतीयते। तस्य उत्तरं ददाति तत्र नागेशभट्टः अपवादवाक्यार्थबोधात् पूर्वं पदपदार्थोपस्थितौ उत्सर्गवाक्यार्थबोधे प्रतिबन्धकाभावात्। तात्पर्यं किमस्ति? वाक्यार्थबोधे पदार्थज्ञानकारणम्। यदा पदानि अपि उपस्थितानि तेषाम् अर्थोऽपि उपस्थितो वर्तते, फलतः तत्र वाक्यार्थबोधः स्वयमेव भवितुमर्हति। तस्य निषेधकं किमपि शास्त्रं न भवितुमर्हति। अपवादवाक्यार्थबोधात् पूर्वं पदपदार्थोपस्थितो, पदस्य उपस्थितिः वर्तते, पदार्थस्य उपस्थितिः नाम ज्ञानं। तर्हि उत्सर्गवाक्यार्थबोधः भविष्यत्येव तस्य कश्चन प्रतिबन्धकः वाक्यार्थबोधेन भवितुमर्हति। एतस्मिन् विषये उच्यते न हि अभावज्ञाने प्रतियोगज्ञानस्य इव प्रतियोगज्ञाने अभावज्ञानस्य कारणता कस्यापि सम्मता। यथा अत्र अभावः, भूतले अभावः, प्रश्नः भवति कस्य अभावः? तो यस्य अभावः स प्रतियोगी भवति। तो अभावज्ञानाय अत्र भूतले अभावः इत्युक्ते कस्य अभावः इति प्रतियोगज्ञानम् अपेक्षते। यावत् प्रतियोगज्ञानं भवति तत्र अभावपदार्थस्य तत्र ज्ञानं भवितुमर्हति। फलतः यथा अभावज्ञानाय पूर्वं ज्ञानात् पूर्वं प्रतियोगिज्ञानं यथा आवश्यकं भवति, तथा उत्सर्गवाक्यार्थज्ञानात् पूर्वं अपवादवाक्यार्थस्य ज्ञानम् आवश्यकं न भवति। यथा तत्र प्रतियोगिज्ञाने अभावज्ञानस्य कारणता न कस्यापि सम्मता। प्रतियोगी कः भवति? प्रतियोगी अत्र भवति यथा घटः। यदा घटस्य ज्ञानं क्रियते तदा घटाभावस्य ज्ञानस्य आवश्यकता न भवति। घटस्य ज्ञानं स्वतः भवति।
एवमेव निषेध्यशास्त्रं यद् वर्तते तस्य प्रतियोगिस्वरूपत्वं, निषेधशास्त्रं यद् वर्तते तस्य अभावस्वरूपत्वं। फलतः यदा निषेध्यशास्त्रस्य ज्ञानं क्रियते तर्हि तद् ज्ञानं कर्तुं शक्यते, किन्तु निषेधशास्त्रस्य यद् ज्ञानं क्रियते कस्य निषेधः इत्यस्य ज्ञानं चेत् न भवति तर्हि साधीयस्य साधुरोधस्य ज्ञानं न भवितुमर्हति इति तस्य तात्पर्यमायाति। यद्यपि अभावपदार्थस्य सामान्येन ज्ञानं भवति, अभावः पदार्थः, अभावः प्रमेयः, अभावः चतुर्विधः, एवं रूपेण अभावज्ञानस्य कृते प्रतिज्ञानस्य आवश्यकता न भवति इति वक्तुं शक्यते। तथापि तत्र मूलस्थाभावज्ञाने तत्र विशिष्टबुद्धौ विशेषणज्ञानत्वेन कार्यकारणभावस्य स्वीकृततया तो तेनैव प्रतियोगी विशेषित अभाववद्बुद्धौ तत्र तादृशज्ञानस्य स्थितिर्भवितुमर्हति। एवं रूपेण एतादृशः विचारः तत्र समाहितः वर्तते। प्रतियोगी ज्ञानं विना निषेध वाक्यर्थासंभवाच्च इत्युक्तं वर्तते। अर्थात यावत् निषेध्यशास्त्रस्य ज्ञानं न भवति तत्र निषेधवाक्यर्थस्यापि ज्ञानं न भवितुमर्हति। यद्यपि एवं न वक्तुं शक्यते, यतोहि न विभक्तौ तस्माः इति यथा एतौ सूत्रं वर्तते इत्यादौ इत्पदस्य अनुवृत्तत्वेन सर्वणेन्द्रियेणैव प्रतिज्ञानस्य जायमानत्वेन पाणिनिसंकेतसम्बन्धेन इत्पदरूप प्रतियोगिता का भावस्य तत्र हलन्त्यमिति वाक्यार्थबोधात् प्रागपि निभुक्तिदशमा इत्यादि शास्त्रबोधसम्भवात् निषेधसाफल्याय निषेध्य शास्त्रसापेक्षत्वेपि निषेधवाक्यार्थबोधं प्रति निषेध्यवाक्यर्थस्य ज्ञानं कारणं वर्तते इत्यत्र न किञ्चित् प्रमाणम्। एवमेव बालके बोधोत्तरमेव इयं शङ्का भवति, कस्य निषेधं विदधाति इदं सूत्रम्। तर्हि संज्ञा निषेधं विदधाति इत्पदार्थस्य ज्ञानं जायते। कस्य संज्ञायाः निषेधं विदधाति तर्हि तुस्माः विभक्तिस्थस्य तत्र विभक्तिस्थाः सकारतवर्गमकाराः एतेषां संज्ञा न भवति। एवं रूपेण तत्र विचारः प्रवर्तते। अत्र अयं नियमः वर्तते, पूर्वं हि अपवादा अभिनिविशन्ते पश्चात् उत्सर्गाः इति नियमः वर्तते। परिभाषा काचन वर्तते एवं एतस्याः परिभाषायाः सत्वेन पूर्वम् अपवादवाक्यार्थस्य निषेधवाक्यार्थस्य ज्ञानं करणीयम्, अनन्तरमेव उत्सर्गशास्त्रस्य ज्ञानं करणीयम् इति कश्चन नियमः अनया परिभाषया बोध्यते। तर्हि कथं भवान् ब्रवीति यत् निषेधकशास्त्रस्य पूर्वं ज्ञानं भवितुम् अर्हति, निषेधशास्त्रस्य भवतु वा न भवतु, एवं तत्र यत् स्वरूपं वर्तते तत् कथम् एतत् कथनं भवतः वर्तते, अन्यथा परिभाषा विरोधः स्यात् इति कस्यचित् कथनं चेत् वर्तते। तस्मिन् विषये समादधाति नागेशभट्टः। लक्षणैकचक्षुष्कः उद्देशतावच्छेदकावच्छिन्ने सर्वत्र उत्सर्गकृत संस्कार बुद्धौ उत्सर्गापवादयोर्विषयव्यवस्थानापत्या भुक्तवन्तं प्रतिमा भुक्ताः इति वाक्यस्य इव अपवादशास्त्रवैयर्थ्यापत्या च अपवादशास्त्रपर्यालोचनेन तद्विषयलक्ष्यसंस्कारं निर्णीय तत् अविषयं तत्तल्लक्ष्यं तद्विषयवाक्योपप्लवद्वारा उत्सर्गेण संस्करोति, अन्यथा विकल्पावत्तिः। एताः पंक्तयः वर्तन्ते नागेशभट्टस्य। तात्पर्यं किमस्ति, तत्र
पदपदार्थज्ञानाय तत्र सामान्याः जनाः शास्त्रकर्तारश्च इति एवं रूपेण तत्र स्वरूपद्वयं तिष्ठति। तो ये शास्त्रकर्तारः सन्ति महर्षि पाणिनिः, महर्षि कात्यायनः, महर्षि पतञ्जलिः, एते सर्वेपि लक्ष्यैकचक्षुष्काः सन्ति। लक्ष्यं दृष्ट्वैव तस्य साधुत्वविषये निर्णयं कर्तुं शक्नुवन्ति। किन्तु अस्मत्सदृशाः ये सामान्याः जनाः ते लक्ष्यं दृष्ट्वा तस्मिन् तत्र साधुत्वम् असाधुत्वं वा निर्णेतुं समर्थाः न भवन्ति। ते किम् आश्रयन्ति? ते सूत्राणि आश्रयन्ति, सूत्राणां व्याख्यानम् आश्रयन्ति, सूत्राणां भाष्यम् आश्रयन्ति, वार्तिकम् आश्रयन्ति। अतः ते लक्षणैकचक्षुष्काः। लक्षणं सूत्रादिकमेव ज्ञानार्थं चक्षुः येषां ते लक्षणैकचक्षुष्काः। ते लक्षणैकचक्षुष्काः किं कुर्वन्ति? उद्देशतावच्छेदकावच्छिन्ने सर्वत्र उत्सर्गकृत संस्कार बुद्धौ उत्सर्गापवादयोर्विषय व्यवस्थानापत्या। तत्र उद्देशतावच्छेदकावच्छिन्ने अर्थात संपूर्णेषु उद्देश्येषु सर्वत्र उत्सर्गकृत संस्कार बुद्धौ। उत्सर्ग शास्त्रस्य सामान्य शास्त्रस्य, सामान्य शास्त्रस्य सर्वत्र प्राप्तिर्भवति। प्रत्येकम् उद्देशे सामान्य शास्त्रस्य प्राप्तिर्भवति। उत्सर्गकृत संस्कार बुद्धौ उत्सर्गापवादयोः विषय व्यवस्थानापत्या। यदा सर्वत्र उत्सर्ग शास्त्रस्य प्राप्तिः, तो कस्मिन् केषु लक्ष्येषु उत्सर्ग शास्त्रस्य प्रवृत्तिः स्यात्, केषु च अपवाद शास्त्रस्य प्रवृत्तिः स्यात्, एतस्मिन् विषयाणां व्यवस्था अनुत्पन्ना भवति। चेत् पूर्वम् उत्सर्गशास्त्रेणैव कार्यं क्रियते, तर्हि उत्सर्गशास्त्रेणैव सर्वं कार्यं स्यात्, तत्र अपवादशास्त्रं व्यर्थं स्यात्। यथा कश्चन भोजनं कृतवान्, पुनः कश्चन कथयति मा भुक्ताः, तर्हि तस्य कथनस्य न किमपि प्रयोजनं सिद्ध्यति। फलतः अत्र किं भवति? अत्र वाक्यस्य यथा अत्र भुक्तवन्तं प्रति मा भुक्तः इति वाक्यस्य नैष्फल्यं वर्तते, तथैव अपवादशास्त्रस्य व्यर्थापत्तिः स्यात् चेत् सर्वत्र लक्ष्येषु उत्सर्गशास्त्रस्य प्रवृत्तिः स्यात्। तेन किं क्रियते? पूर्वम् अपवादशास्त्रस्य पर्यालोचनं क्रियते। अपवादशास्त्रस्य केषु केषु स्थलेषु लक्ष्येषु प्रवृत्तिर्भवति, तान् तत्र एवं तत्र अपवादशास्त्र विषय लक्ष्य संस्काराणां निर्णयं विधाय अपवादशास्त्रस्य ये अविषयाः यानि ये अविषयाः लक्ष्य विशेषाः सन्ति, तेषु तत्र उत्सर्गशास्त्रस्य प्रवृत्तिः भवति। तद विषय वाक्योपलब्धद्वारा उत्सर्गेण संस्करोति। एतस्य किं तात्पर्यम्? प्रतिलक्ष्यं सूत्र वाक्योपप्लवः। यदा उदाहरणत्वेन दीयते, एकमेव इको यणिति सूत्रं शुद्ध्युपास्यः मध्वरिधात्रंशालाकृतिः इति चतुर्षु लक्ष्येषु न प्रवर्तते। अपितु तत्र युकोयणि सूत्रस्य कृते तत्र शुद्ध्युपास्य इति सूत्र इति लक्ष्यस्य कृते भिन्नम् युकोयणि सूत्रम्, एवमेव मध्वर इत्यस्य कृते भिन्नं, धात्रंश इत्यस्य कृते भिन्नं, प्लाकृति इत्यस्य कृते भिन्नं। कथं भिन्नं भवति? एकमेव सूत्रं सर्वत्र प्रवर्तते इति वयं जानीमः। तत्र कथं भवन्तः कथयन्ति यत् प्रत्येकं सूत्रं भिन्नं भवति? तत्र कारणम् इत्थमस्ति,
प्रत्युच्चारणे शब्दो भिद्यते। फलतः यदा वयं शुद्ध्युपास्य इति सूत्रं लक्ष्यं साधयामः तर्हि यदा अत्र इकोणि सूत्रं प्रवर्तितं कथयामः तर्हि तत्सूत्रं भिन्नं भवति उच्चारणभेदात्। एवमेव तत्र प्रतिलक्ष्यं तत्र सूत्रस्य तस्य सूत्रस्य तस्य लक्ष्यस्य सिद्धये सूत्रवाक्यस्य उपप्लवं भवति, कल्पना भवति तथा। अतः तत् उपप्लवितं यत् सूत्रं तस्मिन्नेव लक्ष्ये प्रवर्तते, अन्यस्मिन् लक्ष्ये न प्रवर्तते इत्यस्य तात्पर्यम्। अतएव नागेशभट्टः कथयति तद् विषय वाक्योपप्लवद्वारा उत्सर्गेण उत्सर्गशास्त्रेण संस्करोति, अर्थात् तत्सूत्रेण तत्र यत् तस्य कार्यं तत् कार्यं तत्र विदधाति चेत् सर्वत्र उत्सर्गस्य शास्त्रस्य प्रवृत्तिः स्यात्, अनन्तरम् अवादशास्त्रमपि प्रवर्तते, तर्हि शास्त्रवैयर्थ्य धिया तत्र वैकल्पापत्तिः स्यात्। एकदा एतत् शास्त्रं कार्यं कुर्यात्, पक्षे च अन्यत् शास्त्रं कार्यं कुर्यात्, अन्यथा उत्सर्गशास्त्र अवादशास्त्रस्य वैयर्थापत्तिः स्यात्। फलतः तत्र अपवादशास्त्रस्य यानि लक्ष्यानि तेषां विषये चिन्तयित्वा तानि लक्ष्याणि विहाय अन्यत्र उत्सर्गशास्त्रस्य प्रवृत्तिर्भवति इत्येव नियमः। एवमेव पूर्व अपवादाः अविनिशन्ते पश्चात् उत्सर्गः इति यस्य तात्पर्यं वर्तते। यद्यपि इत्थमपि वर्तते यथा कस्यचित् प्रत्ययादेः विधानं सञ्जातम् अनन्तरं तस्य लुक् भवति, यथा वारि इत्यत्र प्रातिपदिकसंज्ञायां जातायां तत्र सुविभक्तिः भवति, अनन्तरं तस्य लुक् भवति। यदा तत्र विधानानन्तरं लुगेव विधानीयं तर्हि तद् विधानमेव व्यर्थं भवति, यतोहि तस्य कार्यस्य विधानस्य एतदेव प्रयोजनं यत्र लक्ष्ये तस्य श्रवणं साधुत्वेन भवेन्नाम, किन्तु अत्र विधाने सत्तस्य लुक् भवति, तर्हि तादृश लुकि कृते सति अत्र भुक्तवन्तं प्रति मा भुक्ताः इति नियमः बाधितः भवति। यदा अभावः एव तस्य करणीयः तर्हि तस्य विधानमेव न स्यात्, तर्हि यद् विधानं तत्र कृतं, यतोहि विधाने सति अनन्तरं लुगेव भवति, तर्हि विधानमेव न करणीयं, तद् विधानं व्यर्थं भवति इति रीत्या लुगादिना तत्र जातिर्वृत्तेः अत्र व्यभिचारः भवति नियमस्य। तर्हि तत्र किं करणीयं? नागेशभट्टः समादधाति येषु स्थलेषु लोपविधानं भवति, लोप शब्देन लुक शब्देन श्लू शब्देन लुप शब्देन, तत्र किं भवति? तत्र अनुपत्तिरेव, तत्र तस्य प्रत्ययादेः अनुपत्तिः अनुत्पत्तिरेव भवति इति कल्पनीयम्। अर्थात् तत्र तस्य विधानं विनैव साधुत्वं स्वीक्रियते तात्पर्यम्। चेदित्थम् उच्यते अनुत्पत्तिरेव भवति, तर्हि वारि इत्यत्र तत्र वारि इति शब्दः एवं अन्येपि एवं भूताः शब्दाः ये सन्ति तत्र निर्विभक्तित्वं सिद्ध्येत। फलतः तत्र तस्य प्रयोगः कथं भवितुमर्हति? नापि केवला प्रकृतिः नापि केवलः प्रत्ययः, अत्र तु केवला प्रकृतिः भवति, तर्हि केवलायाः प्रकृतेः प्रयोगः कथं स्यात् इत्यपि कश्चन प्रश्नः भवितुमर्हति। अतः तत्र तस्य विधानं विधाय अनन्तरं यदा लुक् क्रियते, यः शुष्यते सा लुप्यमानार्था विधायि इति रीत्या तादृशं पदं विभक्त्यन्तं स्वीकृत्य तथा प्रयोगः क्रियते। अतः भवतु नाम तत्र लोपः, किन्तु सः अर्थः तत्र भवत्येव इति कथम् एतस्य नागेशकस्थनस्य संगतिः भवितुमर्हति इति कश्चन प्रश्नः भवति। एतस्य समाधानम् एतदेव करणीयम्।
यत्र अनुत्पत्तिर्नाम तत्र तादृश विभक्ति जनक अर्थ संप्रापकत्वे सति तत्र अभावत्वम्, अर्थात विभक्त्यन्तस्य यः अर्थः संपद्यते तस्य अर्थस्य तत्र आरोपं विधाय तत्सूत्रं तत्र निवर्तते, अर्थात तत्र सूत्रस्य प्रत्यय विधाने सति यः अर्थः आगच्छति तम अर्थं तु तत्र स्थापयति, किन्तु तं प्रत्ययं तत्र न विदधाति, अर्थात तस्य अनुत्पत्तिरेव भवति इति एतस्य प्रश्नस्य समाधानं भवितुमर्हति। यदा तत्र एवं स्वीक्रियते न्यायानङ्गीकारेऽपि विकल्पापत्तेः सद्भावः, अयं न्यायः वर्तते, पूर्वं हि अपवादानि विशन्ते पश्चात् उत्सर्गाः इति लयस्य आश्रयणं न क्रियते चेत् तदा विकल्पापत्तिः स्यात्। अत्र अभिनिविशन्ते इत्यस्य किं तात्पर्यम्? एतस्य अर्थं वदति नागेशभट्टः, बुद्ध्यारूढाः भवन्ति, पूर्वं हि अपवादाः विद्यारूढाः भवन्ति, अनन्तरम् उत्सर्गाः बुद्ध्यारूढाः भवन्ति। उत्सर्ग अपवादशास्त्रस्य यानि लक्ष्यानि सन्ति तानि तत्र अपवार्य उत्सर्गशास्त्रस्य अन्येषु लक्ष्येषु प्रवृत्तिर्भवति इत्यर्थः। लक्ष्यैकचक्षुष्कसु तत्तच्छास्त्र पर्यालोचनं विनापि अपवाद विषयं परित्यज्य उत्सर्गेण लक्ष्य संस्कारं जानीते, किन्तु ये लक्ष्यैकचक्षुषा सन्ति कुत्र कस्य शास्त्रस्य प्रयोगः भवितुमर्हति, कस्य शास्त्रस्य प्रयोगः न भवितुमर्हति इति ते लक्ष्यं दृष्ट्वैव जानन्ति इति कृत्वा अपवादशास्त्रस्य यानि लक्ष्याणि सन्ति तानि विहाय अन्यानि लक्ष्याणि तत्र उत्सर्गशास्त्रेण ते संस्कारं कुर्वन्ति। प्रश्नः अत्र पुनः उत्तिष्ठति यत् किमर्थं तत्र तेषां लक्ष्यसंस्कारविधानाय सूत्राणां प्रवृत्तेः आवश्यकता भवति। यदा लक्ष्यस्य साधुत्वं ते लक्ष्यैकचक्षुष्काः लक्ष्यं दृष्ट्वैव जानन्ति, तर्हि किमर्थं तत्र सूत्रप्रवृत्तिः क्रियते इति कश्चन प्रश्नः भवितुमर्हति। तस्मिन् विषये समादधाति नागेशभट्टः कथयति यत् तस्यापि शास्त्र प्रक्रिया स्मरण पूर्वक प्रयोगे एव धर्मोत्पत्ते, अर्थात ये लक्ष्यैकचक्षुषा सन्ति तेऽपि तानि सूत्राणि तत्र प्रवर्त्य तैश्च लक्ष्यं संस्कृत्येव ते प्रयोगं कुर्वन्तु इत्येषां कृतेऽपि तथा कथनं वर्तते यतो शास्त्र प्रक्रिया स्मरण पूर्वक प्रयोगे धर्मोत्पत्ते इति भाष्यकारेण प्रतिपादितम्। शास्त्रज्ञान पूर्वक प्रयोगे धर्म, यत्र अयं प्रश्नः उत्थापितः प्रयोगे धर्मः तत्र ज्ञाने धर्मः अवश्युत प्रयोगे, तत्र भगवता भाष्यकारेण तत्र समाहितं यत्र शास्त्रज्ञान पूर्वक प्रयोगे धर्म, न केवलं प्रयोगे धर्म भवति। अस्मात् हेतोः अत्र एतत् समाधानं वर्तते। तदुक्तं प्रकल्प चापपाद विषयं तत उत्सर्गः प्रवर्तते। अपवाद विषयं प्रकल्प्य, प्रकल्प इत्यस्य अर्थः भवति परित्यज्य। अपवाद विषयाः ये सन्ति लक्ष्य विशेषाः तान् परित्यज्य अन्यत्र लक्ष्येषु उत्सर्गशास्त्रस्य प्रवृत्तिर्भवति इत्यर्थः। केचन प्रकल्प इत्यस्य भिन्नं स्वरूपं प्रतिपादयन्ति। यत्तु प्रकल्प च इत्यस्य अयम् अर्थः यथा न संप्रसारणे संप्रसारणम् इति वचनात् परस्य यणः पूर्वं संप्रसारणं पूर्वश्रुतन्निमित्तः प्रतिषेधः इति अभ्यस्त संज्ञा सूत्रे कैयटस्य कथनं वर्तते उभयभ्यस्तम् इति सूत्रे।
किन्तु तादृशः विचारः अत्र नास्ति, अर्थात् तादृशं तात्पर्यम् एतस्य नास्ति। न सम्प्रसारणे सम्प्रसारणम् इति सूत्रस्थ भाष्येण स विरोधः स्यात्। तत्र हि प्रतिपादं वर्तते, तत्र न सम्प्रसारणे सम्प्रसारणम् इत्यत्र सम्प्रसारणग्रहणम् अत्र ज्ञापयति पूर्वतत् यत्र परस्य यणस्य पूर्वस्य यणस्यापि सम्प्रसारणं प्राप्तं भवति, परस्यापि सम्प्रसारणं प्राप्तं भवति, तर्हि पूर्वस्य पूर्वं सम्प्रसारणं स्यात्। तन्न सम्प्रसारणे सम्प्रसारणम् इत्यस्य निषेधः कथं भवितुमर्हति? न सम्प्रसारणे सम्प्रसारणम् इति सूत्रं व्यर्थीभूय कल्पयति यत्र द्वे सम्प्रसारणे भवतः तत्र परस्य यणस्य पूर्वं सम्प्रसारणं भवति, पूर्वस्य तु तन्निमित्तकं प्रतिषेधः भवति। एवं रूपेण तत्र ज्ञापनं क्रियते। अथवा सम्प्रसारणाश्रयस्य प्रतिषेधः इति कथनम् उचितं भवति। तत्र न हि न्यायेन सिद्धे एवं उक्तिः उचिता इति अत्र तात्पर्यम्। तो सम्प्रसारणस्य कार्यस्य प्रतिषेधः भवति। अतः प्रकल्प इत्यस्य परित्यज्य इत्येव यः नियमः कथितः वर्तते स एव विषयः उचितः वर्तते। अतएव नागेशभट्टः कथयति तस्मात् न्यायस्य मदुक्त एव विषयः इति बोध्यते। अयमपि तत्र कश्चन नियमः भवति, अपवादवाक्यार्थं विना न उत्सर्गवाक्यार्थबोधः इत्यपि केचन कथयन्ति। प्रकल्पचापवाद विषयं तथा उत्सर्गः प्रवर्तते इत्यस्य, किन्तु एतदपि तात्पर्यं तस्य नास्ति। कथं नभियुक्तो तुस्मा इति शास्त्रे तुष्पदार्थज्ञानमात्रेण पादीनामेव तद्विषयत्वाभावबुद्ध्या तेषु हलन्त्यं सूत्रप्रवृत्त्या सूक्तिं रूपविभक्तिपदार्थज्ञानं सुलभम् इति लिखितम्। अर्थात् नभियुक्तो तुस्मा इति शास्त्रे तुष्पदार्थज्ञानमात्रेण तत्र तुस् इत्यस्य ज्ञानं भवति। तर्हि पादीनां विषये अर्थात् यथा सुप् इति पकारः वर्तते, औट् इति टकारः वर्तते, तत्र तु नभियुक्तौ इति सूत्रनिषेधस्य अप्राप्तिरेव न स्यात्। तद्विषयत्वाभावबुद्ध्या नभियुक्तौ तुस्मा इति निषेध सूत्रविषयत्वाभावबुद्ध्या तेषु हलन्त्यसूत्रप्रवृत्त्या अर्थात् सुप् इत्यादि शुट् इत्यादि तत्र औट् इत्यादि विषये तत्र प्रवृत्तिः स्यादेव। फलतः तत्र यदा तत्र सुहलन्त्यसूत्रप्रवृत्तिः स्यात् तेषां ज्ञानं स्यात् पकारादेः, तर्हि सुप् इत्यस्यापि ज्ञानं स्यात्, तिङ् इत्यस्यापि ज्ञानं स्यात्। तर्हि यदा सुप् तिङ् इति विभक्तिरूपज्ञानं भवति तदा विभक्तो तस्मा इति सूत्रस्य वाक्यार्थबोधः भवितुमर्हति। फलतः न कश्चन दोषः। तो अत्रापि उपदेशे इत्यस्य तत्र सम्बन्धः भवति। उपदेशे एव अत्र एतत् सूत्रस्य प्रवृत्तिः भवति, अन्यत्र न भवति। अतएव अत्रापि अर्थात् हलित सूत्रे अन्तमिति स्यात् इति सूत्रे इत्यर्थके हलन्त्यमित्यत्रापि उपदेशे इति शब्दस्य सम्बन्धः भवति। अर्थात् उपदेशे हलित सूत्रे अन्तमिति स्यात् इत्येव तस्य तात्पर्यम् आयाति। तद्वललभ्यम् अर्थमाह सूत्रे इति। एवं रूपेण प्रथमस्य आवर्तितस्य हलन्त्यमित्यस्य व्याख्यानं तत्र विदुषा नागेशभट्टेन सम्यक्तया विहितम्। द्वितीयं यत् हलन्त्यं पदं हलन्त्यमिति सूत्रं यस्य उपदेशेन्त्यं हलित् स्यात् इत्यर्थः वर्तते, तस्यापि व्याख्यानं भिन्नतया नागेशभट्टेन विहितम्। ईदृशं च तद् व्याख्यानम् उच्यते। हलन्त्यम् इत्यत्र यथा पूर्वमस्माभिः उक्तम् आसीत् उपदेशेन्त्यं हलित् स्यात् इत्यर्थके हलन्त्यमिति सूत्रे समासः नास्ति। अत्र असमस्तम् एतत् सूत्रं वर्तते। कथम् असमस्तं वर्तते? एतस्मिन् विषये
स्वयमेव नागेश भट्टः प्रस्तौति समासे अन्त्य शब्दस्य पूर्व निपातापत्ते यतो हि हलन्त्यम इति सूत्रे हलम हल इति पदम विशेषण वर्तते, अन्त्यम इति पदम विशेषणं वर्तते। तदा अत्र कर्मधारय समासः स्यात्, अन्त्यम च यत् हल इति हलन्त्यम इति स्वरूपं न भवितुमर्हति। कथं न भवितुमर्हति? यतो हि अत्र विशेषणं विशेष्येण बहुलम् इति सूत्रे विशेषण विशेष तत्र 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 विशेषणम् इति शब्दः प्रथम विशेषणं विशेष्येण बहुलम् इति सूत्रे तत्र विशेषणम् इति शब्दः तत्र प्रथमान्तनिविष्टः वर्तते, न तु विशेष्य इति शब्दः। फलतः समाजशास्त्रे यत् प्रथमादृष्टं तदुपसर्जनं स्यात्। प्रथमादृष्टं समासोपसर्जनम् इति सूत्रेण प्रथमादृष्टं तत्र विशेषणवाची शब्दः स्यात्, तस्यैव तत्र उपसर्जनसंज्ञा स्यात्। उपसर्जनं पूर्वम् इति सूत्रेण तस्य प्रयोगः पूर्वं स्यात् इति कृत्वा अत्र अन्त्यं हल अन्त्य हल इति समासे सति स्वरूपं स्यात्, न तु तत्र हलन्त्यम् इति स्वरूपं स्यात्। फलतः अत्र समासः नाश्रीयते। यदा समासः नाश्रीयते तर्हि हलन्त्यम् इति तत्र प्रयोगः कथं भवति इत्यस्मिन् विषयेपि शङ्का जायते। एतस्मिन् विषये अतीव शोभनतया प्रतिपादयति नागेशभट्टः। सः कथयति अत्र कर्मधारयोग्यपदानां समासाभावस्य सूत्रकारशैली सिद्धत्वात्। कर्मधारयोग्यपदानां यत्र कर्मधारय समासः भवितुमर्हति तत्र समासाभावः समासस्य अभावं स्वीकरोति सूत्रकारः। एतादृश सूत्रकारस्य शैली वर्तते। एतस्य तात्पर्यं किमस्ति? एतस्य तात्पर्यं वर्तते यत् यत्र समासे समासाभावे वा कश्चन विशेषः नास्ति तादृश कर्मधारयोग्यपदानां तत्र तत्र समासाभावम् इच्छति सूत्रकारः इति तस्य तात्पर्यम्। यत्र च समासे कृते सति कश्चन विशेषः भवति, समासे अकृते कश्चन विशेषः न भवति, कश्चन तस्मिन् विषये तु तथा भवत्येव। यथा एकाच इति शब्दः वर्तते, एकाच निपाते एकाज्नाङ्, अत्र एकाच इति शब्दः वर्तते। एकश्चासौ अच् इति एकाच। यदा समासः न क्रियते तदा एकोच इति स्वरूपं स्यात्। समासः क्रियते तदा एकाच इति स्वरूपं भवति। अत्र समासे सति भिन्नं स्वरूपं, समासाभावे भिन्नं स्वरूपम् इति कृत्वा अत्र समासः क्रियते कर्मधारय समासः, किन्तु अत्र नास्ति। अत्र समासे कृते सति तत्र वैरूप्यम् अपि स्यात्। फलतः अत्र हलन्त्यम् इत्येव क्रियते। कर्मधारयोग्यपदानां समासाभावस्य सूत्रकारशैली सिद्धत्वाच्च एव रूपेण समाहितः। यः विषयः भाष्ये समागतः तं विषयमपि आदाय अत्र कश्चन विशेष विचारः अत्र कृतः वर्तते। सः कः वर्तते इत्यस्मिन् विषये उच्यते। यदा अत्र यदा हलन्त्यम् इत्युच्यते यत् अन्त्यं हल तदिति भवति।
हल इत्यनेन हल प्रत्याहार घटक वर्णाः एव गृह्यन्ते। फलतः प्रत्येकं हल स्वतन्त्रं वर्तते। यः प्रत्येकं हल वर्णः स्वतन्त्रः वर्तते, तो प्रत्येकं वर्णः हल वर्णः स्वं प्रति अन्त्यः भवति। अतएव सर्वोऽपि हल तं तं समुदायं प्रति अन्त्यः भवति इति निश्चप्रचम्। तथापि अन्त्यपदोपदेश पदाभ्यां प्रत्यासत्या अज्ञात स्वस्वरूप ज्ञापकोच्चारण विषय समुदायं प्रति अन्त्य इह गृह्यते। अतएव तत्र भाष्यकारोऽपि तत्र व्यवसितानां यत् अन्त्यं तद् गृह्यते। के पुनर्व्यवसिताः? धातु प्रातिपदिक प्रत्यय निपातागमादेशाः इत्यत्र। तो तेषां यत् स्वरूपं तत्र प्रत्यासित उपस्थितत्वात् अत्र अज्ञात स्वरूप ज्ञापकोच्चारण विषय समुदाय तादृशः समुदाय का धात्वादि समुदाय एव रूपेण गृह्यते। यद्यपि अज्ञात स्वरूप ज्ञापकोच्चारण विषय समुदाय सैव उपदेश पदार्थत्वेन गृह्यते। आद्योच्चारण उपदेशः अर्थात् यत्र उपदेश शब्दः भावगहन्तः तदैव तादृशः अर्थः आपद्येत। फलतः अत्र कश्चन विषयः अत्र उपस्थितः भवति। तथापि अत्र प्रत्यासत्य अज्ञात स्वरूप ज्ञापकोच्चारण विषयत्वरूपेण यत् अत्र गृहीतं वर्तते तादृश समुदायं प्रति यः अन्त्यः वर्णः तस्य इत्संज्ञा भवति एवं रूपेण अत्र प्रतिपादितम्। अतएव मकारस्य इत्संज्ञा परित्राणार्थं स्थमोरुकारश्चरितार्थः। अत्र स्थम इत्यत्र यः उकारः पठितः वर्तते सः चरितार्थः भवति। कथं चेत् उकारः तत्र न स्यात्, समित मकारस्य इत्संज्ञा स्यात्, स न भवेत् तत्र उकारः तत्र पठितः। संयोग समुदायोपदेश एव सर्वत्र तात्पर्येण अव्याना नान्तरिकता तेषाम् अज्ञात स्वरूप ज्ञापकत्वा भावात् समुदाय एव उपदेश शब्दस्य प्रवृत्तिर्भवति। यादृशः समुदाय तत्र उपस्थितः भवति, तत्रैव ऋषीणां तात्पर्यं वर्तते। फलतः यद्यपि समुदाय नान्तरिकतया ते सर्वेपि वर्णाः प्रविष्टाः भवन्ति, तथापि तेषाम् अज्ञात स्वरूप ज्ञापकोच्चारण स्वरूपं यद् वर्तते तदैव गृह्यते। तत्र सर्वेषु समुदायेषु तत्र अज्ञात स्वरूप ज्ञापकोच्चारण विषयता न भवितुमर्हति इति कृत्वा यत्र अज्ञात स्वरूप ज्ञापकोच्चारण विषयता वर्तते तस्यैव समुदायस्य अत्र उपदेशपदेन ग्रहणं भवति। तस्यैव अन्त्यस्य तत्र इत्संज्ञा अनेन सूत्रेण भवति। अतएव अत्र लिखितं वर्तते उपदेशे अन्त्यं हलित् स्यात्। उपदेशे इत्यत्र या सप्तमी स विद्यमानार्थिका अर्थात् उपदेशे विद्यमानस्य अन्त्यस्य हलः इत्संज्ञा भवति इत्यर्थः। यः अन्त्यं हत् इति भवति। तेन किं भवति? अयुण् इत्यादौ णादीनां हल प्रत्याहार सिद्ध्युत्तरं तत्सिद्धि। तात्पर्यं किमस्ति एतस्य? अर्थात् अयुण् इत्यादि सूत्रेषु यदा णकारस्य इत्संज्ञा भवति, णकारस्य इत्संज्ञानन्तरमेव लोपः न भवति, अन्यथा अणादि प्रत्याहाराणां सिद्धिः एव न स्यात्। अतएव सिद्धान्तकौमुद्यां लौक सिद्धान्तकौमुद्यां लिखितं भवति अणादयो अणाद्यर्थः। अणादयः सन्ति तेषां मुख्यं प्रयोजनं वर्तते अणादि प्रत्याहार सिद्धिः। अतएव तेषाम् अणादि प्रत्याहार ग्रहणे विषये आवश्यकता भवति, किन्तु ग्रहण विषये तत् तेषाम् इत्संज्ञा भवति। अतएव तद् लिखितं वर्तते प्रत्याहारेषु तां न ग्रहणमिति। अतएव उक्तम् अत्र अन्यत्र तु अन्तरङ्गत्वात् प्रायः उच्चारणेन अभिव्यक्त्यस्य तद् अव्यवधानेनैव इत्संज्ञा। अन्यत्र अर्थात् तत्र आगमादिषु प्रत्यादेशागमादिषु तत्र उच्चारणेन अभिव्यक्तस्य उच्चारणेन यस्य अभिव्यञ्जनं भवति तत् अव्यवधानेनैव पूर्वम् इत्संज्ञानन्तरं तत्र तेषाम् उपस्थितिः भवति। अतएव नागेशभट्टः कथयति पदार्थोपस्थितिः अनुबन्ध विनिर्मुक्तस्यैव।
यदा तत्र रामशब्दात् बहुत्वविवक्षायां सप्तमी बहुवचनस्य सुप् इत्यस्य विधानं भवति, किन्तु तत् सुप् इति न प्रवर्तते। सुप् इत्यस्य विधान समये उपकारस्य संज्ञायां जातायां तत्र उपस्थितिः सु इत्यस्यैव भवति। तेन राम सु इत्येव जायते, अनन्तरं तत्र तत्तत् कार्ये कृते सति तत्र रामेषु इति शब्दः निष्पद्यते। तो पदार्थोपस्थितिः अनुबन्धविनिवृत्तस्यैव इति नियमः वर्तते। अत्र कारणं किम्? तत्र उपदेशोत्तरकाला इत संज्ञा इति तत्र नाझलो सूत्रभाष्ये लिखितं वर्तते। वाक्यापरिसमाप्ति न्याये वर्णानाम् उपदेशस्तावत् उपदेशोत्तरकाला इत संज्ञा, इत संज्ञोत्तरकाला आदिरन्तेन इति प्रत्याहार एवं रूपेण तत्र तादृशं स्वरूपं तस्य वर्तते। तो नाझलो इति सूत्रभाष्ये तथा प्रतिपादितं। धुट् इत्यादौ सानुबन्धकात् विभक्ति कथं भवति? तत्र यतोहि यदा तत्र अर्थवत्ता केवलं धकारे वर्तते, न तु धुट् इति समुदाये, तर्हि ध इत्यनेनैव प्रातिपदिक इत्यस्य प्रातिपदिकस्य तस्मादेव विभक्त्युत्पत्तिः स्यात्। कथं धुट् इत्यस्मात् तत्र प्रवृत्तिः भवति इति कश्चन तत्र विचारः आयाति। तस्मिन् विषये भाष्यकारः कथयति, अयं तत्र नागेशभट्टः प्रतिपादयति, धुट् इत्यादौ सानुबन्धात् विभक्तिस्तु तेनैव अनुबन्ध विनिर्मुक्तोपस्थितेः तस्यैव अर्थवत्वात् सुलभात्। अर्थात् अनुबन्ध विनिर्मुक्तस्य तस्य तत्र धुडादि आगमस्य प्रत्यादेश्च तत्र स्थितः यः अर्थः तस्य अर्थस्य धुडादौ तत्र आरोपः भवति। आरोपात् अर्थवत्ता तत्र सिद्ध्यते। अतएव अत्र उच्यते धुट् इत्यादि सानुबन्धकात् सानुबन्धात् विभक्तिस्तु तेनैव अनुबन्ध विनिर्मुक्तोपस्थितेः तस्यैव अर्थवत्वात्। अर्थात तस्य तन्निष्ठा या अर्थवत्ता तस्य धुट् इत्यादौ आरोपात् आरोपित अर्थवत्ता वर्तते, तां स्वीकृत्यैव अत्र विभक्त्युत्पत्तिः जायते। इत संज्ञा कार्यं तु यत्र संज्ञा तत्रानर्थाख्या तदुपस्थाप्ये एव। इत संज्ञा कुत्र करणीया? इत संज्ञा कार्यं कुत्र भवति? यतोहि यदा इत संज्ञा तत्र कार्यं स्यात्, यत्र तु इत संज्ञा न भवति तत्र कार्यं कथं स्यात्? तत्रोच्यते इत संज्ञा कार्यं तु यत्र संज्ञा तत्र अनर्थक्यात्। यत्र संज्ञा क्रियते तर्हि तस्य अनर्थक्यं वर्तते। इत संज्ञा कार्यं तत्र न भवितुमर्हति, किन्तु यत्र तस्य उपास्थापनं भवति तत्रैव इत संज्ञा विहिता। यत्रैव टित्, अतएव धुट् इत्यस्य टित्वात् आदौ तस्य विधानं वर्तते। कित् यद्वर्तस्य अन्ते विधानं वर्तते। मित् इत्यत्र तथा अन्त्यात् पूर्वम् अन्त्याचः पूर्वं विधानं भवति। एवं इत संज्ञा कार्यत् कार्यं वर्तते। संज्ञा यत् संज्ञा कार्यं नाम इत संज्ञोद्देश्यं यत् कार्यं तत् कार्यं तत् उपस्थाप्य एव भवति, अन्यत्र न भवति। अतएव स्वरादिकार्यं तथैव वर्तते। अतएव अत्र लिखितं स्पष्टं चेदं तित् स्वरितम् इति सूत्रे कैयटे इत्यत्र कैयटेन लिखितं। तदा इत्थं भवति यथा वैयाकरण इति शब्दः निष्पद्यते। व्याकरणमधीति वेत्ति वा वैयाकरणः। व्याकरणमधीते वेत्ति वा वैयाकरणः इत्यत्र आदिवृद्धिं प्रबाध्य यवा तत्र नयवाभ्यां पदान्ताभ्यां पूर्वताभ्याम् ऐच् इति सूत्रेण अत्र ऐजागमः भवति। तो ऐजागमे सति अत्र तत्र ऐच् घटकः यः चकारः तस्य तत्र सत्त्वात् तन्निमित्तकं चिता इति सूत्रेण स्वरस्य प्रवृत्तिः कथं न भवति? वैयाकरणः इत्यत्र उच्यते वैयाकरणे चित् स्वरस्तु न। कथं? यतोहि तत्र चकारः यः वर्तते स तत्र मुख्यः चकारः नास्ति, अपितु तत् सदृशः वर्तते। तस्य इत चकार सदृशत्वे तत्त्वाभावः। तो इत चकार सदृशं तद्वर्तते, किन्तु सः इत्संज्ञकः नास्ति चकारः।
अतः चित् स्वरः तत्र न भवितुमर्हति। विभक्त्यादि संज्ञापि सूत्रान्तर्गतानाम् एव तत्रैव न विभक्तो इत्यादि प्रवृत्ति। अत्र शंका भवति, विभक्ति संज्ञा कस्य भवति? तो प्रकृतेः विहितानां सुपां तिङां वा विभक्ति संज्ञा, आहेषित सूत्र घटकानां सुपां वा तिङां वा विभक्ति संज्ञा इत्यपि प्रश्नः भवति। एतस्य प्रश्नस्य समाधानं किं भवितुमर्हति? नागेशभट्टः कथयति तत्र विभक्त्यादि संज्ञापि सूत्रान्तर्गतानाम् तथा षोडशो षष्ठाभ्यां विस् गेभ्यां विस् गसिभ्यां विस् वसोसां ज्ञो सुप् एवं स्तुप् तिप्तजी सिप्तस्थां विभस्म तातां झा था साथां दौरि वै वहीं। अत्र सूत्रद्वये ये तत्र स्वादयः तिवादयः पठिताः सन्ति, तत्र सूत्र घटकानामेव तेषां विभक्ति संज्ञा भवति। यदा भूधातोः तिप् प्रत्ययः तदा तस्य विभक्ति संज्ञा न भवति। एवं राम शब्दात् यदा सुप् प्रत्ययः तदा तस्य विभक्ति संज्ञा न भवति। अर्थात् सोजस्नो इति घटकाः ये प्रत्ययाः सुप्रभृतयः सन्ति, सूत्र घटकानां तेषां विभक्ति संज्ञा भवति। तत्रैव सुप् इति प्रत्याहारोपि निष्पद्यते, तत्रैव तिङ् इति प्रत्याहारोपि निष्पद्यते। अतः तत्रत्यानामेव अत्र विभक्ति संज्ञापि भवति इति तात्पर्यम्। विभक्ति संज्ञापि सूत्रान्तर्गतानामेव तत्रैव न विभक्तो इत्यादीनां प्रवृत्तिः भवति। अतएव इदम् इष इत्यादौ एण्त्वा सवर्णग्रहणं प्राप्त्यम् अप्रत्ययित्वेन निषिध्यते, अन्यथा कथं निषेधः स्यात्? यतो हि इष इत्यनेन केवल इ इत्येव गृह्यते। अतएव इ इत्यनेन दीर्घाणां स्थाने दीर्घः, ह्रस्वानां स्थाने ह्रस्वः, प्लुतानां स्थाने प्लुतः इ इत्यस्य प्रवृत्तिर्न भवति। कथं? तस्य विधीयमानत्वात्। अन्यथा इष इति रूपे तत्र अण्त्वाभावात् तत्र प्रवृत्तिरेव न स्यात् अप्रत्यय इत्यस्य। अतएव अत्र तथा अप्रत्यय इति निषेधस्य तत्र प्रवृत्तिर्भवति इति भाष्यकारस्य उक्तिरपि वर्तते। अत्रापि कश्चन प्रश्नः भवति, यथा अनेकाल षित् सर्वस्य इति सूत्रे अनेकाल षित् सर्वस्य यदा यः षित् भवति सोऽपि अनेकाल वर्तते। यः षित् नास्ति तथा भूतः कश्चन आदेशः यः अनेकाल वर्तते स तु अनेकाल अस्त्येव। फलतः तत्र सर्वत्र अनेकालत्वेनैव सर्वत्र सर्वादेशः स्यात्, पुनः षित् ग्रहणम् अनेकाल षित् सर्वस्य सूत्रे कथम् इति प्रश्नः उदेति। तत्र षित् ग्रहणाभावे षित् कारणादेव सर्वादेशत्वं स्यात् इति भाष्ये प्रश्नाय उत्थापितः सूत्र विशेषे। तत्र समाधानम् उक्तं तत् संज्ञक शकारकरणात् भूतपूर्व अनेकाल्त्वमादाय सर्वादेशत्वम् इत्यस्य तात्पर्यं वर्तते। किन्तु तत्र एका परिभाषा ज्ञापते, भवन्तः जानन्ति एव, तत्र नानुबन्धकृतम् अनेकाल्त्वम् इति अनुबन्धकृतम् अनेकाल्त्वं न भवितुमर्हति इति कृत्वा तत्र षिद्ग्रहणं चर्यार्थं भवति। इत्थम् अत्र विचारः नागेशभट्टेन सूत्रद्वये दत्तः। यद्यपि अत्र अनुबन्धः अनेकान्ताभाः इति आदाय नागेशभट्टस्य अपरोपि विचारः वर्तते, किन्तु एतत् सूत्रविषये यः मुख्यः विचारः स अस्माभिः तत्र भवतां सर्वेषां समक्षम् उपस्थापितम्। इत्थम् अत्र नागेशभट्टेन भट्टोजीदीक्षितेन च हलन्त्यमिति सूत्रविषये उभौ अपि एतौ विद्वांसौ सम्यक् विचारं कृतवन्तः सन्ति। एतदेव उक्त्वा अहं विरमामि। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।